श्री शिवपार्वती कवचम्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ। सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण। भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। शिवं शान्तं जगन्नाथं पार्वतीं करुणामयीं ययोः स्मरणमात्रेण सर्वरक्षा प्रवर्तते। नमः शिवाय शम्भवे पार्वत्यै च नमो नमः। ययोः प्रसादात् सिद्धिः स्यात् पालयेतां ममाश्रितं। जगदुत्पत्तिसंहार स्थितिकारणरूपिणौ तौ नमामि महादेवौ सर्वरक्षां प्रयच्छतां। भक्तवत्सलरूपेण कृपया परिपालितौ ययोः कृपाकटाक्षेण नश्यन्ति विघ्नसङ्कटा। हर गौरी जगन्नाथौ संसारार्णवतारकौ शरणं यामि देवेशौ रक्षेतां सर्वतो मम। अनादिनिधनौ देवौ सर्वकारणकारणौ ययोः स्मरणमात्रेण भयक्लेशो विनश्यति। त्रैलोक्यनाथौ वरदौ शिवपार्वती ईश्वरौ अनुगृह्णीतां मां नित्यं शान्तिं कुरुतां मम। ययोः पदाम्बुजं नित्यं भजतः श्रद्धयान्वितः तस्य जीवनमार्गेऽपि न भवेत् किञ्चिदापदः। इदं कवचमद्भुतं शिवपार्वत्य उदीरितं यः पठेत् श्रद्धया नित्यं तस्य रक्षा ध्रुवा भवेत्। श्री शिवपार्वती कवचं श्री शिवपार्वत्यार्पणमस्तु।